श्रीमते रामानुजाय नमः। श्रीशुक उवाच प्रलम्बपकचाणूरतृणावर्तमहाशनैः मुष्टिकारिष्टद्विविधपूतनाकेशिधेनुकैः अन्यैश्चासुरभूपालैर्बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलीमागतसंश्रयः। प्रलम्बपकचाणूरतृणावर्तमहाशनैः मुष्टिकारिष्टद्विविधपूतनाकेशिधेनुकैः अन्यैश्चासुरभूपालैर्बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलीमागतसंश्रयः। ते पीडितानि विविशुः कुरु पाञ्चालकेकयान् शाल्वान् विदर्भान् निषधान् विदेहान् कौशलानपि एके तमनुरुन्धानां ज्ञातयः पर्युपासते हतेषु षट्सु बालेषु देवक्या औग्रसेनिना। सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बहु देवक्या हर्षशोकविवर्धनः। भगवानपि विश्वात्मा विदित्वा कंसजं भयं यदूनां निजनाथानां योगमाया समादिशत्। गच्छ देवी व्रजं भद्रे गोपगोभिरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्य नन्दगोकुले अन्याशकं संविघ्ना विवरेषु वसन्तिः। देवक्या जठरे गर्भं शेषाख्यं धाम मामकं तन् सन्निकृष्य रोहिण्या उदरे सन्निवेशय। अताहमंशभागेन देवक्या पुत्रतान् शुभे प्राप्स्यामि तव यशोदायां नन्दपत्न्यां भविष्यसि। अर्चिष्यन्ति मनुष्याः स्वां सर्वकामवरेश्वरीं धूपोपहारबलिभिः सर्वकामवरप्रदां। नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति भद्रकालीति विद्या वैष्णवीति च कुमुदा चण्डिका कृष्णा माधवी च कन्यकेति च माया नारायणीशानि शारदेत्यम्बिकेति च। गर्भसङ्कर्षणात् तं वै प्राहुसङ्कर्षणं भुवि रामेति लोकरमणात् बलभद्रं बलोच्छ्रयात्। सन्दिष्टैवं भगवता तथेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गाङ्गता तत्तथा करोत्। गर्भे प्रणीते देवक्या रोहिणीं योगनिद्रया अहो विश्रंसितो गर्भ इति पौराविचक्रुषुः। भगवानपि विश्वात्मा भक्तानां भयङ्करः आवेशांशभागेन मन आनकदुन्दुभेः स बिभ्रत्पौरुषं धाम विराजमानो यथा रविः दुरासतो दिदुर्धर्षो भूतानां सम्बभूवः। ततो जगन्मङ्गलमच्युतांशं समाहितं शूरसुतेन देवी ददार सर्वात्मकमात्मभावम् आत्मभूतं काष्ठा यथानन्दकरं मनस्तः। सा देवकी सर्वजगन्निवासभूता नितरां न रेजे भोजेन्द्रगेहे निकृषिकेव रुद्धा सरस्वती ज्ञानखले यथा सती। तां वीक्षकं सह प्रभयाजितान्तरा विरोचयन्तीं भवनं शुचिस्मिताम् आहैष मे प्राणहरो हरिर्गुहा ध्रुवं श्रितो यन्न पुरेयमीदृशी। किमद्य तस्मिन् करणीयमाशु मेयदर्थतन्त्रो न विहन्ति विक्रमं श्रिया स्वसुर्गुरुमत्या वधोऽप्यं यशः श्रियं हन्त्यनुकालमायुः। स एष जीवन् खलु सम्परेतो वर्तेत योऽन्त्यन्तनृशंसितेन देहे मृते तं मनुजा शपन्ति गन्ता तमोऽन्धं तनुमानिनो ध्रुवम् इति घोरतमाद्भावात् सन्निवृत्तः स्वयं प्रभुः आसे प्रतीक्षन् सज्जन्म हरेर्वैरानुबन्धकृत्। आसीन संविशंस्तिष्ठन् भुञ्जान पर्यटन् महीं चिन्तयानो हृषीकेशम् अपश्यत् तन्मयं जगत्। ब्रह्मा भवश्च तत्रैत्यं मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गीर्भिर्वृषणम् ऐडयन्। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। एकायनोऽसौ द्विफलस्त्रिमूलश्चतुरसः पञ्चविधः षडात्मा सप्तत्वदश अष्टविटवो नवाक्षो दशच्छदि द्विकगोह्यादिवृक्षः। त्वमेक एवास्य सतः प्रसूतिस्त्वं सन्निधानं तम् अनुग्रहश्च त्वन्माया संवृतचेतसस्त्वां पश्यन्ति नाना न विपश्चितो ये। विवर्षीरूपाण्यवबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्वोपपन्नानि सुखावहानि सतामभद्राणि मुहुःखलानां। त्वय्यम्बुजाक्षाखिलसत्त्वधाम्नि समाधिना वेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाब्धें। स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवार्णवं भीममदभ्रसौहृदाः भवत्पदाम्भोरुहनावमत्र ते निधायाता सदनुगृहो भवान्। ये न्यर्विन्दाक्ष विमुक्तमानिनः त्वय्यस्तभावाद् अविशुद्धबुद्धयः आरुह्य कृच्छेन परं पदं ततः पतन्त्यधो नादृतयुष्मदङ्ग्रयः।
तथा न ते माधव तावका क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भया कानिकमूर्धसु प्रभो सत्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रिय उपायनं वपुः वेदक्रियायोग तव समाधिभिः तवार्हणं येन जनः समीहते सत्वं न चेद्धातरितं निजं भवेत् विज्ञानमज्ञानभिदापमार्जनं गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्म कर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्याम् अनुमेयवर्त्मनो देवक्रियायां प्रतीयन्त्यथापि हि शृण्वन् गृह्णन् संस्मर्यन्श्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु त्वच्चरणारविन्दयोः आविष्टचेता न भवाय कल्पते दिष्ट्या हरेस्या भवतः पदो भुवो भारोपनीतस्तव जन्मनेशितुः दिष्ट्याङ्कितां त्वत्पदकैः सुशोभनैः द्रक्ष्यामगाम्यां च तवानुकम्पितां न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोधः स्थितिरप्यविद्यया कृता यतस्त्वय्यभयाश्रयात्मनि मत्स्याश्वकृच्छकच्छप नृसिंह वराह हंस राजन्य विप्र विबुधेषु कृतावतारः त्वं पासिनस्त्रिभुवनञ्च यथाधुनेश भारं भुवो हर यदुत्तमवन्दनन्ते दिष्ट्याम्बते कुक्षिगतः परं पुमान् अंशेन साक्षात् भगवान् भवाय नः मा भूद्भयं भोजपतेर्मुमूर्षोः गोप्ता यदूनां भविता तवात्मजः श्रीशुक उवाच इत्यभिष्टूय पुरुषं यद्रूपम् अनिदं यथा ब्रह्मेशाणौ पुरोधाय देवा प्रतीययुर्दिवम् इत्यभिष्टूय पुरुषं यद्रूपम् अनिदं यथा ब्रह्मेशाणौ पुरोधाय देवाः प्रतीययुर्दिवम् हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे द्वितीयोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु।